श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 82तमः सर्गः। श्रुत्वा तु भीमनिर्ह्रादम् शक्राशनिसमस्वनम् वीक्षमाणा दिशः सर्वाः दुद्रुवुः वानरर्षभाः। तानुवाच ततः सर्वान् हनूमान् मारुतात्मजः विषण्णवदनान् दीनान् त्रस्तान् विद्रवतः पृथक्। कस्माद्विषण्णवदनाः विद्रवध्वे प्लवङ्गमाः त्यक्तयुद्धसमुत्साहाः शूरत्वं क्वनु वो गतम्। पृष्ठतोऽनुव्रजध्वं माम् अग्रतो यान्तमाहवे शूरैरभिजनोपेतैः अयुक्तं हि निवर्तितुम्। एवमुक्ताः सुसंहृष्टाः वायुपुत्रेण वानराः शैलशृङ्गाण्यगांश्चैव जगृहुः हृष्टमानसाः। अभिपेतुश्च गर्जन्तः राक्षसान् वानरर्षभाः परिवार्य हनूमन्तम् अन्वयुश्च महाहवे। सतैर्वानरमुख्यैश्च हनूमान् सर्वतो वृतः हुताशन इवार्चिष्मान् अदहत् शत्रुवाहिनीम्। स राक्षसानां कदनं चकारसु महाकपिः वृतो वानरसैन्येन कालान्तकयमोपमः। स तु कोपेन चाविष्टः शोकेन च महाकपिः हनूमान् रावणिरथे पातयन्महतीं शिलाम्। तामापतन्तीं दृष्ट्वैव रथः सारथिना तदा विधेयाश्वसमायुक्तः सुदूरम् अपवाहितः। तमिन्द्रजितमप्राप्य रथस्थं सहसारथिं विवेशधरणीं भित्त्वा सा शिला व्यर्थमुद्यता। पातितायां शिलायां तु रक्षसां व्यथिता च मोहो निपतन्त्या च शिलया राक्षसामधिता भृशम्। तमभ्यधावन् शतशः नदन्तः काननौकसः ते द्रुमांश्च महावीर्याः गिरिशृङ्गाणि चोद्यताः क्षिपन्तीन्द्रजितः सङ्ख्ये वानरा भीमविक्रमाः। वृक्षशैलमहावर्षं विसृजन्तः प्लवङ्गमाः शत्रूणां कदनं चक्रुः नेदुश्च विविधैः स्वरैः। वानरैस्तैर्महावीर्यैः घोररूपा निशाचराः वीर्यादभिहता वृक्षैः व्यवेष्टन्तरणाजिरे। स्वसैन्यम् अभिवीक्ष्याथ वानरार्दितमिन्द्रजितो प्रगृहीतायुधः क्रुद्धः परान् अभिमुखो ययौ। सशरौघानवसृजन् स्वसैन्येनाभिसंवृतः जघानकपिशार्दूलान् स बहून् दृष्टविक्रमः। शूलैरशनिभिः खड्गैः
पट्टिसैः कूटमुद्गरैः ते चाप्यनुचरास्तस्य वानरान् जघ्नुरोजसा सस्कन्धविटपैः सालैः शिलाभिश्च महाबलः हनुमान् कदनं चक्रे रक्षसां भीमकर्मणाम् स निवार्य परानीकम् अब्रवीत् तान् वनौकसः हनुमान् सन्निवर्तध्वं न नः साध्यमिदं बलम् त्यक्त्वा प्राणान् विवेष्टन्तः रामप्रियचिकीर्षवः यन्निमित्तं हि युध्यामः हता सा जनकात्मजा इममर्थं हि विज्ञाप्य रामं सुग्रीवमेव च तौ यत्प्रतिविधास्येते तत् करिष्यामहे वयम् इत्युक्त्वा वानरश्रेष्ठः वारयन् सर्ववानरान् शनैः शनैरसन्त्रस्तः सबलः सन्न्यवर्तत ततः प्रेक्ष्य हनूमन्तं व्रजन्तं यत्र राघवः सहोतु कामो दुष्टात्मा गतश्चैत्यनिकुम्भिलाम् निकुम्भिलाम् अधिष्ठाय पावकं जुहवेन्द्रजित् यज्ञभूम्यान्तु विधिवत् पावकस्तेन रक्षसा हूयमानः प्रजज्वाल मां शशोणितभुक्तदा सोर्चिः पिनद्धः ददृशे होमशोणिततर्पितः सन्ध्यागत इवादित्यः सुतीव्रोऽग्निः समुत्थितः अथेन्द्रजिद्राक्षसभूतये तु जुहावहव्यं विधिना विधानवित् दृष्ट्वा व्यतिष्ठन्त च राक्षसास्ते महासमूहेषु नयानयज्ञाः इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 82तमः सर्गः।